अथ चतुर्दशोऽध्यायः मैत्रेय उवाच भृग्वादयस्ते मुनयो लोकानां क्षेमदर्शिनः गोप्तर्यसति वै नृणां पश्यन्तः पशुशाम्यताम् वीरमातरमाहूय सुनीथां ब्रह्मवादिनः प्रकृत्य सम्मतं वेन मभ्यषिञ्चन् पतिं भुवः श्रुत्वा नृपासनगतं वेन मत्युग्रशासनं निलिल्युर्दस्य वः सद्यः सर्पत्रस्ता इवाखवः स आरूढ नृपस्थान उन्नद्धोष्टविभूतिभिः अवमेने महाभागान् स्तब्धः सम्भावितः स्वतः एवं मदान्ध उत्सिक्तो निरङ्कुश इव द्विपः पर्यटन् रथमास्थाय कम्पयन्निव रोदसे न यष्टव्यं न दातव्यं नाहोतव्यं द्विजाः क्वचित् इति न्यवारयद्धर्मं भेरीघोषेण सर्वशः वेनस्यावेक्ष्य मुनयो दुर्वृत्तस्य विचेष्टितं विमृश्य लोकव्यसनं कृपयोचुः स्म सत्रिणः अहो उभयतः प्राप्त लोकस्य व्यसनं महत् दारुण्युभयतो दीप्ते इव तस्करपालयोः अराजकभयादेश कृतो राजा तदर्हणः ततोऽप्यासीद्भयं त्वद्य कथं स्यात् स्वस्ति देहिनाम् अहेरिव पयः पोषः पोषकस्याप्यनर्थभृत् वेनः प्रकृत्यैव खलः सुनीथा गर्भसम्भवः निरूपितः प्रजापालः स जिघांसति वै प्रजाः तथापि सान्त्वये मामुम् नास्मांस्तत्पातकम् स्पृशेत् तद्विद्वद्भिरसद्वृत्तो वेनोऽस्माभिः कृतो नृपः सान्त्वितो यदि नो वाचं न गृहीष्यत्यधर्मकृत् लोकधिक्कारसन्दग्धं दहिष्यामः स्वतेजसा एव मध्यवसायैनं मुनयो गूढमन्यवः उपब्रज्याब्रुवन् वेनं सान्त्वयित्वा च सामभिः मुनय ऊचुः नृपवर्य निबोधैतत् यत्ते विज्ञापयाम भोः आयुः श्रीबलकीर्तीनां तव तात विवर्धनम् धर्म आचरितः पुंसाम् वाङ्मनः काय बुद्धिभिः लोकान् विशोकान् वितरत्यथानन्त्यमसङ्गिनाम् स ते मा विनशेद्वीर प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपति रैश्वर्यादवरोहति राजन्न साध्वमात्येभ्यः चोरादिभ्यः प्रजा नृपः रक्षन् यथा बलिं गृह्णन् इह प्रेत्य च मोदते यस्य राष्ट्रे पुरे चैव भगवान् यज्ञपूरुषः इज्यते स्वेन धर्मेण जनैर्वर्णाश्रमान्वितैः तस्य राज्ञो महाभाग भगवान् भूतभावनः परितुष्यति विश्वात्मा
तिष्ठतो निजशासने। तस्मिंस्तुष्टे किमप्राप्यं जगतामीश्वरेश्वरे लोकाः सपालाह्ये तस्मै हरन्ति बलिमादृताः। तं सर्वलोकामरयज्ञसङ्ग्रहम् त्रयीमयं द्रव्यमयं तपोमयं यज्ञैर्विचिद्रैर्यजतो भवायते राजन् स्वदेशाननुरोद्धुमर्हसि। यज्ञेन युष्मद्विषयैर्द्विजातिभिर्वितायमानेन सुराः कलाहरेः स्विष्टाः सुतुष्टाः प्रदिशन्ति वाञ्छितो तद्धेलनं नार्हसि वीरचेष्टितुम्। बेनौ वाच बालिशावत यूयं वा अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा जारं पतिमुपासते। अवजानन्त्यमी मूढा नृपरूपिणमीश्वरं नानुबिन्दति ते भद्र मिह लोके परत्र च। को यज्ञपुरुषो नाम यत्र भो भक्तिरीदृशी भर्तृस्नेहविदूराणां यथा जारे कुयोषिताम्। विष्णुर्विरिञ्चो गिरिश इन्द्रो वायुर्यमो रविः पर्जन्यो धनदः सोमः क्षितिरग्निरपाम्पतिः। एते चान्ये च विबुधाः प्रभवो वरशापयोः देहे भवन्ति नृपतेः सर्वदेवमयो नृपः। तस्मान् मां कर्मभिर्विप्रा यजध्वं गतमत्सराः बलिं च मह्यं हरत मत्तोऽन्यः कोऽग्रभुक् पुमान्। मैत्रेयो वाच इत्थं विपर्ययमतिः पापीयानुत्पथं गतः अनुनीयमानस्तद्याञ्चाम् न चक्रे भ्रष्टमङ्गलः। इति ते सत्कृतास्तेन द्विजाः पण्डितमानिना भग्नायां भव्ययाञ्चायां तस्मै विदुरचुक्रुधुः। हन्यतां हन्यतारेष पापः प्रकृतिदारुणः जीवं जगदसावाशु कुरुते भस्मसाद्ध्रुवम्। नायमर्हत्य सद्वृत्तो नरदेव वरासनम् योधि यज्ञपतिं विष्णुं विनिन्द्यत्यनपत्रपः। को वैनं परिचक्षीत बेनमेकमृते शुभम् प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनः। इत्थं व्यवसिताहन्तु मृषयो रूढमन्यवः निजघ्नुर्हुङ्कृतैर्वेनं हतमच्युतनिन्दया। ऋषिभिः स्वाश्रमपदौ गते पुत्रकलेवरम् सुनीथा पालयामास विद्यायोगेन शोचते। एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुता हुत्वाग्नीन् सत्कथाश्चक्रु रूपविष्टाः सरित्तटे। वीक्ष्योत्थितांस्तदोत्पाता नाहुर्लोकभयङ्करान् अप्यभद्रमनाथाय दस्युभ्यो न भवेद्भुवः।
एवं ऋषन्त ऋषयो धावतां सर्वतो दिशं पांसुः समुत्थितो भूरिश्चोराणामभिलुम्पताम् तदुपद्रवमाज्ञाय लोकस्य वसुलुम्पताम् भर्तर्युपरते तस्मिन्नन्योन्यं च जिघांसताम् चोरप्रायं जनपदं हीनसत्त्वमराजगं लोकान्नावारयन् शक्ता अपि तद्दोषदर्शिनः ब्राह्मणः समदिक्षान्तो दीनानां समुपेक्षकः श्रवते ब्रह्म तस्यापि भिन्नभाण्डात्पयो यथा नाङ्गस्य वंशो राजर्षे रेषसंस्थातुमर्हति अमोघवीर्या हि नृपा वंशेऽस्मिन् केशवाश्रयाः विनिश्चित्यैव मृषयो विपन्नस्य महीपतेः ममन्थुरूरुं तरसा तत्रासीद्बाहुको नरः काककृष्णोति ह्रस्वाङ्गो ह्रस्वबाहुर्महाहनुः ह्रस्वपान्निम्ननासाग्रो रक्ताक्षस्ताम्रमूर्धजः तं तु ते वनतं दीनं किं करोमीति वादिनं निषीदेत्यब्रुवं स्तात स निषादस्ततोऽभवत् तस्य वंशास्तु नैषादा गिरिकाननगोचराः येनाहरज्जायमानो वेनकल्मषमुल्बणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते निषादोत्पत्तिर्नाम चतुर्दशोऽध्यायः।